उत्तरकाण्डं सर्गं 7। नारायणगिरिं तेदु गर्जन्तो राक्षसाम्बुदाः ववृषुशरवर्षेण वर्षेणेवाद्रिमम्बुदाः श्यामावदातस्थैर्विष्णुर्नीलैर्नक्तञ्चरोत्तमैः वृतोञ्चनगिरीवासीद्वर्षमाणैः पयोधरैः शलभा इव केदारं मशका इव पावकं यथा मृतखडं दंशा मकरा इव चार्णवं तथा रक्षोधनुर्मुक्ता वज्रानिलमनोजवाः हरिं विशन्ति स्म शरा लोका इव विपर्यये स्यन्दनैः स्यन्दनगदा गजैश्च गजपृष्ठगाः अश्वारोहास्तथाश्वैश्च पादाताश्चाम्बरे स्थिताः राक्षसेन्द्रा गिरिनिभाः शरैः शक्त्यर्ष्टितोमरैः निरुच्छ्वासं हरिं चक्रुः प्राणायामा इव द्विजं निशाचरैस्ताड्यमानो मीनैरिव महोदधिः शार्ङ्गमायम्य दुर्धर्षो राक्षसेभ्यो सृजच्छरान् शरैः पूर्णायदो सृष्टैर्वज्रवक्त्रैर्मनोजवैः चिच्छेद विष्णुर्निशितैः शतशोथ सहस्रशः विद्राव्यशरवर्षेण वर्षं वायुरिवोद्धितं पाञ्चजन्यं महाशङ्खं प्रधत्मौ पुरुषोत्तमः सोऽम्बुजो हरिणाध्मादः सर्वप्राणेन शङ्कराट ररास भीमनिर्ह्रादस्त्रैलोक्यं व्यथयन्निव शङ्खराजरवःसोधत्रासयामास राक्षसान् मृगराज इवारण्ये समदानिव कुञ्जरान् न शेगुरश्वाः संस्थातुं विमधा कुञ्जराभवन् स्यन्दनेभ्यश्च्युता वीराः शङ्खरावितदुर्बलाः शार्ङ्गचापविनिर्मुक्ता वज्रतुल्याननाशराः विदार्यतानि रक्षांसि सुपुङ्खा विविशुः क्षितिं विद्यमाना शरैः सङ्ख्ये नारायणकरच्युतैः निपेदू राक्षसा भूमौ शैला वज्रहता इव व्रणानि परगात्रेभ्यो विष्णुचक्रकृतानि वै असृक्षरन्ति धाराभिः स्वर्णधारा इवाचलाः शङ्खराजरवश्चाभिशार्ङ्गचापरवस्तथा राक्षसानां रवांश्चाभिग्रसते वैष्णवो रवः तेषां शिरोधरान् धूताञ्चरध्वजधनूंषि च रथान् पताकां स्तूणीरांश्चिच्छेदसहरिशरैः सूर्यादिवकराघोरा ऊर्मयः सागरादिव पर्वतादिव नागेन्द्रा धारौका इव चाम्बुदाद तथा शार्ङ्गविनिर्मुक्ताः शरा नारायणेरिताः निर्धावन्तीशवस्तूर्णं शतशोधसहस्रशः शरभेण यथा सिंहाः सिंहेन द्विरथा यथा द्विरदेन यथा व्याघ्रेण द्वीपिनो यथा द्वीपिनेव यथा श्वानश्युना मार्जारका यथा मार्जारेण यथा सर्पा सर्पेण च यथा कवः तथा ते राक्षसा सर्वे विष्णुना प्रभविष्णुना द्रवन्ति द्राविताश्चान्ये शायिताश्च महीतले राक्षसानां सहस्राणि निहत्य मधुसूदनः
वारिजं पूरयामास तोयदं सुरराडिव नारायणशरत्रस्तं शङ्खनादसुविह्वलं ययौ लङ्कामभिमुखं प्रभग्नं राक्षसं बलं प्रभग्ने राक्षसबले नारायणशराहते सुमाली शरवर्षेण निववाररणे हरिम् स तु तं छादयामास निहार इव भास्करं राक्षसाः सत्त्वसम्पन्नाः पुनर्धैर्यं समादधुः अथ सोऽभ्यपदद्रोषाद्राक्षसो बलदर्पितः महानादं प्रकुर्वाणो राक्षसाञ्जीवयन्निव उत्क्षिप्य लम्बाभरणं धुन्वन् करमिव द्विपः ररास राक्षसो हर्षात् स तडित्तो यदो यथा सुमालेर्नर्दतस्तस्य शिरोज्ज्वलितकुण्डलं चिच्छेदयन्तुरस्वाश्च भ्रान्तास्तस्य दुरक्षसः तैरश्वैर्भ्राम्यदे भ्रान्तैः सुमाली राक्षसेश्वरः इन्द्रियाश्वैः परिभ्रान्तैर्धृतिहीनो यथा नरः ततो विष्णुं महाबाहुं प्रापतन्तं रणाजिरे हृदे सुमालेरश्वैश्च रथे विष्णुरथं प्रति मालीचाभ्यद्रवद्युक्तः प्रगृह्य सशरं धनुः मालेर्धनुश्च्युता बाणाः कार्तस्वरविभूषिताः विविशुर्हरिमासाद्य क्रौञ्चं पत्ररथा इव अद्यमानः शरैः मालिमुक्तैः सहस्रशः चुक्षुभेन रणे विष्णुर्जितेन्द्रिय इवाधिभिः अधमौर्वीस्वनं श्रुत्वा भगवान् भूतभावनः मालिनं प्रति बाणौकान् ससर्जारिनिषूदनः ते मालिदेहमासाद्य वज्रविद्युत्प्रभाशराः पिबन्दिरुधिरं तस्य नागा इव सुधारसं मालिनं विमुखं कृत्वा शङ्खचक्रगदाधरः मालिमौलिं ध्वजं चापं वाजिनश्चाप्यपादयद विरधस्तु गदां गृह्य माली नक्तञ्चरोत्तमः आपुप्लुवे गदापाणिर्गिर्यग्रादिव केसरी गदया गरुडेशानमीशानमिव चान्तकः ललाटदेशेभ्यः नद्वज्रेणेन्द्रो यथाचलं गदयाभिहतस्तेन मालिना गरुडो भृशं रणात् पराङ्मुखं देवं कृतवान् देवनातुरः पराङ्मुखे कृते देवे मालिना गरुडेन वै उदतिष्ठन्महाञ्छब्दो रक्षसामभिनिर्दतां रक्षसां रवदां रावं श्रुत्वा हरिहयानुजः तिर्यगास्ताय संक्रुद्धः पक्षीशे भगवान् हरिः पराङ्मुखोऽप्युत्ससर्ज मालेश्चक्रं जिघांसया तत्सूर्यमण्डलाभासं स्वभासा भासयन्नभः कालचक्रनिभं चक्रं माले शीर्षमपातयद तच्छिरो राक्षसेन्द्रस्य चक्रकृतं विभीषणं पपाद रुधिरोद्गारिपुरा राहुशिरो यथा ततः सुरैः सुसंहृष्टैः सर्वप्राणसमीरितः सिंहनादरवोन्मुक्तः साधु देवेदिवादिभिः मालिनं निहतं दृष्ट्वा सुमाली माल्यवानपि
सबलौ शोकसन्तप्तौ लङ्कामेव प्रधावितौ गरुडस्तु समाश्वस्तः सन्निवृत्य यथा पुरा राक्षसान् द्रावयामास पक्षवादेन कोपितः चक्रकृत्तास्य कमला गदा सञ्चूर्णितो रसः लाङ्गलग्लपितद्ग्रीवा मुसलैर्भिन्नमस्तकाः केचिच्चैवासिनाच्छिन्नास्तथान्ये शरपीडिताः निपेदुरम्परात्तूर्णं राक्षसाः सागराम्भसि नारायणो बाणवराशनीभिर्विधारयामास धनुर्विमुक्तैः नक्तञ्चरान्मुक्तविधूदकेशान्यथा शनीभिः सतडिन्महाभ्राः भिन्नादपत्रं पदमानमस्त्रं शरैरपध्वस्तविनीतवेषं विनिःसृतान्ध्रं भयलोलनेत्रं बलं तदुन्मत्ततरं बभूव सिंहार्दितानामिव कुञ्जराणां निशाचराणां सहकुञ्जराणां रवाश्च वेगाश्च समं बभूवुः पुराणसिंहेन विमर्दितानां ते वार्यमाणा हरिबाणजालैः स्वबाणजालानि समुत्सृजन्तः धावन्ति नक्तञ्जरकालमेघा वायुप्रभिन्ना इव कालमेघाः चक्रप्रहारैर्विनिकृतशीर्षाः सञ्चूर्णिताङ्गाश्च गदाप्रहारैः असिप्रहारैर्द्विविधा विभिन्नाः पतन्ति शैला इव राक्षसेन्द्राः विलम्बमानैर्मणिहारकुण्डलैर्निशाचरैर्नीलबलाहकोपमैः निपात्यमानैर्ददृशे निरन्तरं निपात्यमानैरिव नीलपर्वतैः इति उत्तरकाण्डे 7मः सर्गः।